इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी गुजराते प्रायशः 60,800 कोटिरूप्यकात्मकानां परियोजनानाम् आधारशिलाम् अस्थापयत्। श्रीमोदी अद्य राजस्थानस्य बांसवाड़ा जनपदे मानगढ़धाम्नः गौरवगाथा इति कार्यक्रमं सम्बोधयन् उक्तवान् यत् भारतस्य अतीत वर्तमान भविष्यच्च आदिवासी समुदायं विना अपूर्णमस्ति। प्रधानमन्त्री अद्य मोरबी इति स्थले मच्छ्नद्यां निर्मितस्य पारगमार्गस्य ध्वस्ततायाः समीक्षायै मोरबी इति स्थलं गतवान्। तत्र मोरबी दुर्घटनायाः विभिन्नेष् पक्षेष् चर्चाम् अकरोत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मु उक्तवती यत् जलसंकटम् इति एका बहुआयामी जटिला च समस्या अस्ति। वैश्विकप्रयासै अस्याः समस्यायाः निराकरणस्य आवश्यकता वर्तते। अपि च भारतीय रिजर्व बैंक इत्यनेन अद्य भूरिशो विक्रयणाय व्यापाराय च डिजिटल रूपी इत्यस्य प्रायोगिकी परियोजना समारब्धा। अथ वार्ताः विस्तरेण। कोटिरूप्यकात्मकानां परियोजनानाम् आधारशिलाम् अस्थापयत्। एतास् परियोजनास् श्रीगोविन्दगुरु विश्वविद्यालयस्य नूतन हरित प्रशासनिक खण्डस्य उद्घाटनेन सह विश्वविद्यालयस्य शैक्षिक खण्डस्य नूतन भवनस्य च आधारशिलायाः संस्थापनमपि सम्मिलितमस्ति। श्रीमोदी आदिवासी स्वतन्त्रता सेनानिनः राजा रूपसिंह नायकस्य सन्त जोलिया परमेश्वरस्य च स्मृतौ प्राथमिक विद्यालयस्य स्मारकाणां च उद्घाटनमपि अकरोत्। प्रधानमन्त्रिणा गोधरा चिकित्सा महाविद्यालयस्य गोधरायां कौशल विश्वविद्यालयेन सह नूतन केन्द्रीय विद्यालयस्यापि आधारशिला स्थापिता। अनन्तरं प्रधानमन्त्री अद्य मोरबी इति स्थले मच्छ्नद्यां निर्मितस्य सेतोः ध्वस्ततायाः समीक्षायै मोरबी इति स्थलं गतवान्। तत्र मोरबी दुर्घटनायाः विभिन्नेष् पक्षेष् चर्चा अभवत्। उच्चस्तरीय गोष्ठ्यां गुजरातस्य मुख्यमन्त्री भूपेन्द्र पटेलः, गृहमन्त्री हर्ष सांघवी, राज्यस्य मुख्य सचिवः, गुजरात आरक्षिबल महानिदेशकः च भागं गृहीतवान्। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारतस्य अतीत वर्तमान भविष्यच्च आदिवासी समुदायं विना अपूर्णमस्ति। देशः तेषां बलिदानस्य ऋणी अस्ति। समुदायस्यास्य सेवां कृत्वा ऋणमिदं अपाकर्तुं शक्यते। श्रीमोदी अद्य राजस्थानस्य बांसवाड़ा जनपदे मानगढ़धाम्नः गौरवगाथा इति कार्यक्रमं सम्बोधयन्नासीत्। प्रधानमन्त्री उक्तवान् यत् भारतीय स्वतन्त्रता संग्रामस्य इतिहासस्य पृष्ठाणि आदिवासिनः वीरताप्रसंगै भरिताः सन्ति। परं स्वतन्त्रतायाः इतिहासे आदिवासी समुदायस्य संघर्षः बलिदानं च समुचितं स्थानं नालभत्। प्रधानमन्त्री उक्तवान् यत् परतन्त्रतायाः आरम्भकालात् समारभ्य विगतशताब्दीं यावत् कदापि तादृशः कालः नास्ति यदा आदिवासी समाजेन स्वतन्त्रतायाः संग्रामस्य नेतृत्वं न कृतं स्यात्। राजस्थाने आदिवासिनः महाराणा प्रतापेन सह सम्पूर्णशक्त्या स्थिताः आसन्। श्रीमोदी उक्तवान् यत् आदिवासी समाजस्य इतिहासः बलिदानगाथां च प्रतिजनं यावत् प्रापणाय आदिवासी स्वतन्त्रता सेनानिनः प्रति समर्पिताः विशेष संग्रहालयाः निर्मीयन्ते। प्रधानमन्त्री उक्तवान् यत् देशे आदिवासी समाजस्य विस्तारः भूमिका च एतावती बृहती अस्ति। एतदर्थं समर्पित भावनया कार्यसम्पादनस्य आवश्यकता अस्ति। सः उक्तवान् यत् देशः आदिवासी समुदायाय एकया स्पष्टनीत्या सह कार्यं करोति। श्रीमोदी उक्तवान् यत् मानगढ़धाम आदिवासीवीराणां बलिदानानां तपस्यायाः देशभक्त्याश्च प्रतीकस्थलं वर्तते। स्वतन्त्रता संग्रामे आदिवासीनां नेतृत्वकर्तारं स्वतन्त्रता सेनानीं गोविन्दगुरुं स्मरन् प्रधानमन्त्री उक्तवान् यत् गोविन्दगुरु स्वकीयं परिवारं गोविन्दगुरुणा स्वकीयं परिवारं विलोपितं परं साहसं न पराजितं न त्यक्तम्। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमः
आकाशवाण्या अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः उक्तवती यत् जलसंकटम् इति एका बहुआयामी जटिला च समस्या अस्ति। वैश्विकप्रयासैः अस्याः समस्यायाः निराकरणस्य आवश्यकता अस्ति। राष्ट्रपतिवर्या कथितवती यत् जलवायु परिवर्तनस्य विपरीतप्रभावेण जलसंरक्षणं गंभीरसमाह्वानं सम्मुखीकरोति। राष्ट्रपतिवर्या अद्य उत्तरप्रदेशस्य ग्रेटर नोएडा स्थले आयोजितस्य भारत जल सप्ताहस्य सप्तमं संस्करणम् उद्घाटयित्वा सम्बोधयति स्म। अवधेयं यत् एतत् सम्मेलनं जल संसाधन नदी विकास गंगा पुनरुद्धार मन्त्रालयेन समायोजितमासीत्। श्रीमती मुर्मुः उक्तवती यत् पूर्वं भारतं जलसंकटं सम्मुखीकुर्वत् आसीत्, परं गतेष् कतिपयवर्षेष् केन्द्रप्रशासनस्य विभिन्नकार्यक्रमैः योजनाभिश्च साहाय्येन देशे जलस्य समस्यायाः समाधानं विधीयमानमस्ति। अत्रान्तरे जलशक्तिमन्त्री गजेन्द्रसिंह शेखावतः स्वीये सम्बोधने जलसंकटस्य समाधानाय समग्रं दृष्टिकोणं स्वीकर्तुम् आहूतवान्, यतोहि वैश्विक जलवायु परिवर्तनस्य कारणेन नैकानि समाह्वानानि देशः सम्मुखीकरोति। सा उक्तवती यत् भारतं जलसंकटं निवारयितुम् अग्रणी अस्ति। अथ प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे प्रशासनेन देशे जलसंरक्षणस्य क्षेत्रे महद्धनम् आवंटितमस्ति। अत्रावसरे उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः गतेष् 5 वर्षेष् जलसंसाधनं व्यवस्थापयितुं राज्यप्रशासनेन ये पदक्रमाः उत्थापिताः सन्ति तेषां सुष्ठुपरिणामाः समायान्ति इति उक्तवान्। भारतीय रिजर्व बैंक इत्यनेन अद्य बहुशो विक्रयणाय व्यापाराय च डिजिटल रूपी इत्यस्य प्रायोगिकी परियोजना समारब्धा। डिजिटल रूपी इत्यस्य उपयोगः आपणेष् प्रशासनिक प्रतिभूतीनां आदानप्रदाने च करिष्यते। रिजर्व बैंक इत्यनेन प्रोक्तं यत् ई रूपी इत्यस्य प्रयोगेण अन्तर्बैंक इति आपणे आदानं प्रदानं च सुगमं भविष्यति। अन्ते क्रिकेट क्रीडावार्तायां श्वः एडिलेड नगरे 20-20 विश्वचषक प्रतिस्पर्धायां भारत बांग्लादेशयोर्मध्ये स्पर्धा भविष्यति। एषा स्पर्धा उभयोः देशयोः कृते महत्वपूर्णा वर्तते, यतोहि विजयी दलस्य प्रवेशः यथासम्भवम् उपान्तिमचक्रे भविष्यति। भारतेन एतावता 3 स्पर्धाः क्रीडिताः, येष् तेन 2 विजिते। बांग्लादेशदलम् अपि 3 मध्ये 2 स्पर्धे विजित्य प्रायशः समानांकावसरे अस्ति। एका आवश्यकी सूचना। प्रियाः श्रोतारः, संस्कृतजगता सम्बद्धैः विभिन्नैः क्रियाकलापैः सम्बलितस्य संस्कृत साप्ताहिकीति विशिष्टकार्यक्रमस्य प्रसारणं आकाशवाण्याः FM गोल्ड प्रवाहिकातः प्रति शनिवासरं मध्याह्ने 20:01 भवति। एषः कार्यक्रमः पुनः अग्रिमदिवसे अर्थात् रविवासरे अपि तस्मिन्नेव काले श्रोतुं शक्ष्यते। अन्ते मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्रमोदी गुजराते प्रायशः 6,800 कोटिरूप्यकात्मकानां परियोजनानाम् आधारशिलाम् अस्थापयत्। श्रीमोदी अद्य राजस्थानस्य बांसवाड़ा जनपदे मानगढ़धाम्नः गौरवगाथा इति कार्यक्रमं सम्बोधयन् उक्तवान् यत् भारतस्य अतीत वर्तमान भविष्यच्च आदिवासी समुदायं विना अपूर्णमस्ति। प्रधानमन्त्री अद्य मोरबी इति स्थले मच्छू नद्यां निर्मितस्य पारगमार्गस्य ध्वस्ततायाः समीक्षायै मोरबी इति स्थलं गतवान्। तत्र मोरबी दुर्घटनायाः विभिन्नेष् पक्षेष् चर्चाम् अकरोत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः उक्तवती यत् जलसंकटम् इति एका बहुआयामी जटिला च समस्या अस्ति। वैश्विकप्रयासैः अस्याः समस्यायाः निराकरणस्य आवश्यकता अस्ति। अपि च भारतीय रिजर्व बैंक इत्यनेन अद्य भूरिशो विक्रयणाय व्यापाराय च डिजिटल रूपी इत्यस्य प्रायोगिकी परियोजना समारब्धा। इति वार्ताः।